हरि ओम गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानः शृण्वन् नोतिभिस्वेदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरि ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवौतोधैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदधे नमः यात इषु शिवनमा शिवं बभूवधे तनुः शिवाचरव्यायातपतयानो रुद्रमृडय याते रुद्रशिवा तनूरघोरा पापकाशिनी दयानस्तनुभाषन्तमया गिरिशन्ताभिजाकशी यामिषुं गिरिशन्तहस्ते बिभर्षस्तवे धृतां कुरु माहिगुं सेः पुरुषं जगते शिवेण वचसा गिरिशाच्छावधामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत् अध्यवोचदधिभक्ता प्रथमो देव्योऽभिषगे अहेगुश्च सर्वान् जम्बयन् सर्वाच्चयातु धान्या असौ व्यस्ताम्रो अरुणोत बभ्रुः सुमङ्गलः ये क्षेमागुं रुद्रा अभितो दिक्षश्रता सहस्रसो वैशाखुं हेडहीमहे असौ व्योपसर्पदिनीलग्रीभोऽभिलोहितः ओदैनं गोपादृशन्नदृशन्नुदहार्यः ओदैनं विश्वाभूतानि सुदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अधो ये अस्य सत्त्वानोऽहं देभ्यो करन्नमः प्रमुञ्चतन्वनस्तमुपयोराग्नियोर्दा याश्च ते हस्तैषवः पराथापगवोपप अवदत्यधनस्त्वकं सहस्राक्षशतेषु ते निषेरिशल्याणामुखाशिवो नः स्वमना भव विज्झिन्दनर्कवर्धिनो विशल्यो बाणवागुमुत अनेशन्नस्येषभापुरस्य निषङ्गतिः या देहेर्मे दुष्टमहस्ते बभूवधे तमो तयास्मान् विश्वधस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधायानातताय धृष्णवे उपाभ्यामुदधे नमो बाहुभ्यां तव दन्वने हरिथे दन्वनो हेतिरस्मान् वृणक्तु विश्वतः अधो ये इषुतिस्तभारे अस्मन्निदेहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ हर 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 ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कौल्याय च नमः भार्याय च भार्याय च नमः प्रधरणाय चोत्तरणाय च नमः आधार्याय च लाभ्याय च नमः षष्ठ्याय च वेन्याय च नमः श्रीगथ्याय च प्रवाख्याय च ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्
उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् संच मे मयश्च मे प्रियं च मे अनुकामश्च मे कामश्च मे सच्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता धर्ता च मे श्रेयमश्च मे धृतिश्च मे विश्वं च मे महच्च मे संविच्च मे ज्ञात्रं च मे सोश्च मे व्रतोश्च मे श्रेयं च मे लयश्च मरुतं च मे अमृतं च मे यक्ष्मं च मे नामयश्च मे दीर्घायुद्धं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सोषा च मे सुदिनं च मे जातवेदसे सुनपामसोममराधिहतो निदहादिवेदः स नः परिषदति दुर्गानि विश्वानावे वसुन्धुम् दुरितात्यग्ने तामग्निवर्णान् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफले सुदुष्टाम् दुर्गाम् देवीकुम् शरणमहम् प्रपद्ये सुतरजरधे नमः अग्ने त्वम् पारयानभ्यो अस्मान् स्वस्ति विरतु दुर्गान् विश्वा राश्च पृथिवे बहुलानि उर्वे भवातोकायमयागतिन्योः विश्वानि नो दुर्गः जातवेदस्यन्दुन्ननामादुरितादिपर्षि अग्ने त्रिवन्मनतायनोऽस्माकम् बोध्यविरातनूनाम् नृतनायतुकम् सहमानमुग्रमग्निकम् भुवेव परमार्थदस्तात् तनः परिषदु दुर्गान् विश्वाश्रमद्देवोदुरितान्ध्यग्ने रत्नवायुवेभ्यो ध्वरेणुतनातः दानभ्यस्तदस्ते वाञ्छाग्नेर्वम् विप्रयस्वात्मभ्यम् चतो भगवानिदस्व मोक्षजुष्टमहिजोषिद्धन्तमेन्द्रविष्णोरणसञ्चरेव नागसुतविष्णुविदम्बदानो वैष्णवीम् लोकहिमानयन्ताम् कात्यायनाय विद्महे कन्यकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् यदक्षरपरभ्रष्टम् मात्राहीनम् तु यद्भवेत् तत्सर्वम् संयताम् देव नारायणि नमोऽस्तुते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि समत्वसायीश्वर अपराधसहस्राणि क्रियन्ते हर्निशम् मया दासोऽयमिति मामत्वा समत्वसायीश्वर अन्यथा शरणम् नास्ति तमेव शरणम् मम तस्मात् कारुण्यभावेन रक्ष रक्षसायीश्वर हरिः ओम् दत्तश्री साईश्वरार्पणमस्तु श्रीगुरुभ्यो नमः हरिः जय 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 गणपति देवा
जय जयकार, बोलो जय जयकार, बोलो जय जयकार साईं बाबा की। बोलो जय जयकार, बोलो जय जयकार, बोलो जय जयकार साईं बाबा की। बोलो जय जयकार, बोलो जय जयकार, बोलो जय जयकार साईं बाबा की। बोलो जय जयकार, बोलो जय जयकार, बोलो जय जयकार साईं बाबा की। साईं
मारुति गंभीर मारुति समस्त लोका सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की।